भवतां समेषां ईपीजी पाठशाला परियोजनायां सुस्वागतं व्याहरामि। अहं वैद्यसुब्रह्मण्याभिधेयः राष्ट्रीयसंस्कृतसंस्थानस्य वेदव्यासपरिसरे व्याकरणविभागे अध्यापकः अस्मि। अधुना पाठे अस्मिन् अहम् अकस्सवर्णे दीर्घः एङः पदान्तादति सर्वत्र विभाषा गोः इति इमानि त्रीणि सूत्राणि अधिकृत्य तथा सर्वत्र विभाषा गोः इति सूत्र संदर्भावसरे आगतां लक्षणप्रतिपदोक्त परिभाषाम् अधिकृत्य च वक्तुमिच्छामि। तेषां विश्लेषणम् अस्मिन् पाठे भविष्यति। अत्र अकस्सवर्णे दीर्घः इति सूत्रमधिकृत्य आदौ प्रतिपादयामि। अस्मिन् सूत्रे द्रष्टव्याः मुख्याः अंशाः के इति चेत् आदौ सूत्रार्थः, ततः परं सूत्रस्य उदाहरणं, ततः परम् इको यनचि इत्यस्मात् सूत्रात् अचिशब्दानुवृत्तेः प्रयोजनम्। एतत् सर्वमुक्त्वा अकोकि दीर्घः इत्येव सूत्ररचना युक्तम् इति विषयमधिकृत्य च अत्र पाठयामि। अकस्सवर्णे दीर्घः, अकः सवर्णे दीर्घः इति त्रीणि पदानि सन्ति अस्मिन् सूत्रे। इको यनचि इत्यस्मात् सूत्रात् अचि इति पदमनुवृत्तं, तच्च सप्तम्यन्तं। तस्य अचि इति सप्तम्यन्तस्य पदस्य एतत् सूत्रोपात्तं सवर्णे इति पदं विशेषणम्। अकः इति पदं पञ्चम्यन्तं च भवति। एवञ्च अकः परत्र यदा सवर्णः अच् भवति तदा पूर्वपरयोः स्थाने दीर्घः एकादेशः भवति इति सूत्रार्थः सिद्धः। एकः पूर्वपरयोः इत्यस्मिन् अधिकारे अस्य सूत्रस्य विद्यमानत्वात् अकः परत्र यदा सवर्णः अच् भवति तदानीं पूर्वत्र वर्तमानस्य अग्वर्णस्य तथा परत्र विद्यमानः यः सवर्णः अज्वर्णः तस्य च मिलित्वा एकः दीर्घः आदेशः भवति। द्विमात्रिकः दीर्घः इति कथ्यते। यस्य वर्णस्य उच्चारणे द्विमात्राकालः अपेक्षितः सः दीर्घः इति कथ्यते। इदं सूत्रम् इको यनचि इत्यस्य अपवादभूतं तथा आद्गुणः इत्यस्य च अपवादभूतं भवति। उदाहरणेन अयं विषयश्च स्पष्टो भविष्यति। दैत्य अरिहि इत्यवस्थायां दैत्य इति अकः परत्र अरिहि इत्यत्र अकारः अज्वर्णः वर्तते। अकः परत्र विद्यमानः अज्वर्णाकारः तत्सवर्णश्च। सवर्णः नाम किम् इति प्रश्ने उदिते तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रेण सवर्णसंज्ञा विहिता। येषां वर्णानां स्थानं तथा आभ्यन्तरप्रयत्नश्च समानः वर्तते तेषां वर्णानां परस्परं सवर्णसंज्ञा। अतः अकारः वर्तते, द्वयोः अकारयोः सवर्णसंज्ञा अस्ति। उभयोः अप्यकारयोः कण्ठस्थाननिष्पन्नत्वात् तथा विवृताभ्यन्तरप्रयत्नवत्वाच्च तयोः अकारयोः स्थानं तथा आभ्यन्तरप्रयत्नश्च एक एव इति कारणात् तयोः सवर्णसंज्ञा वर्तते। एवं च दैत्य अरिहि इत्यत्र अकः परत्र सवर्णः अच् अस्ति इति कारणात् तयोः अवर्णयोः स्थाने पूर्वत्र परत्र च वर्तमानयोः तयोः अवर्णयोः स्थाने दीर्घसंज्ञकः आदेशः प्रवर्तते। दीर्घसंज्ञकाः के इति चेत् आ इ उ ऋ
ये वो अय्यौ एते वर्णाः दीर्घसंज्ञकाः। एतेषु अकार अकारयोः स्थाने पूर्वत्र परत्र च वर्तमानयोः तयोः द्वयोः अकारयोः स्थाने कः दीर्घसंज्ञकः आदेशः कर्तव्यः इति चेत् स्थानसाम्यमादाय स्थानेन्तरतमः इति सूत्रानुसारम् आकारः दीर्घसंज्ञकः आदेशः क्रियते। दैत्यारिः इति रूपं सिद्धम्। दैत्यारिः इत्यवस्थायाम् अवर्णाद् अच् परत्र वर्तते, अतः अत्र आद्गुणः इति सूत्रेण गुणः प्राप्नोति। अवर्णाद् अचि परे पूर्वपरयोः एकः गुण आदेशः स्यात् इत्यर्थकेन आद्गुणः इति सूत्रेण गुणे प्राप्ते गुणं बाधित्वा अकस्सवर्णे दीर्घः इति सूत्रेण दीर्घः आदेशः प्रवर्तते। एवं च अस्मिन् स्थले यदा अकारात् परत्र सवर्णः अच् अकारः भवति तदानीं गुणस्य प्राप्तिः, अतः आद्गुणः इत्यस्य अपवादत्वं सिद्धम् अस्य सूत्रस्य। श्री ईशः इत्यवस्थायाम् इत्यस्मिन् लक्ष्ये ईकारः वर्तते श्री इत्यत्र, ततः परम् ईशः इत्यत्र च ईकारः वर्तते। तयोः द्वयोः ईकारयोः तालुस्थानं तथा विवृताभ्यन्तरप्रयत्नश्च वर्तते, अतः तयोः ईकारयोः सवर्णसंज्ञा अस्ति। अतः अकः परत्र सवर्णः च वर्तते इति कारणात् तयोः ईकारयोः स्थाने दीर्घसंज्ञकः ईकारः स्थानसाम्यमादाय तालव्यः ईकारः प्रवर्तते। श्रीशः इति रूपं सिद्धम्। एवं श्री ईशः इत्यत्र इको एनच् इति सूत्रेण अनादेशः प्राप्तः। इग्वर्णः वर्तते श्री इत्यत्र, ततः परम् ईशः इत्यत्र ईकारः अज्वर्णः वर्तते, अतः इकः परत्र अच् अस्ति इति कारणात् इको एनच् इति सूत्रेण यनादेशश्च प्राप्तः। यनादेशे प्राप्ते तं यनादेशं बाधित्वा अकस्सवर्णे दीर्घः इति सूत्रेण अत्र दीर्घः प्रवर्तते। एतावता इको एनच् इति सूत्रस्य वैयर्थ्यं न, यत्र असवर्णः अच् परत्र वर्तते तत्र इको एनच् इति सूत्रं चरितार्थं। सुधी उपास्यः ईकारात् परत्र उकारः वर्तते, तयोः सवर्णसंज्ञा नास्ति स्थानभेदात्। ईकारः तालव्यः, उपास्यः उकारः ओष्ठ्यः, अतः असवर्णे अचि परे तत्र इको एनच् इत्यस्य चारितार्थ्यम्। अस्य सूत्रस्य अपरमेकम् उदाहरणं पश्यामः। विष्णु उदयः, तत्र विष्णु इत्यत्र उकारः वर्तते, उदयः इत्यत्र च उकारः वर्तते। उकारः ओष्ठ्यः, पूर्वत्र परत्र विद्यमानयोः अनयोः उकारयोः स्थानसाम्यं प्रयत्नसाम्यं च वर्तते, अतः उभयोः उकारयोः सवर्णसंज्ञा अस्ति। एवं च उकारात् अकः परत्र सवर्णः अच् अस्ति इति कारणात् पूर्वपरयोः तयोः उकारयोः स्थाने दीर्घः आदेशः कर्तव्यः। तत्र स्थानसाम्यमादाय पुनः दीर्घः ऊकारः आदेशत्वेन प्रवर्तते तयोः उकारयोः स्थाने। तथा च विष्णुदयः इति रूपं सिद्ध्यति। अत्रापि विष्णु उदयः इत्यत्र इको एनच् इति सूत्रेण उकारस्य स्थाने वकारादेशः प्राप्तः। प्राप्ते सति तं बाधित्वा अकः उकारात् परत्र सवर्णः च वर्तते इति कारणात् दीर्घे कृते विष्णुदयः इति रूपम्। एवं च विष्णुदयः इत्यवस्थायां यनादेशे प्राप्ते यनादेशं बाधित्वा अनेन सूत्रेण दीर्घे विष्णुदयः इति रूपम्। अतः इदं सूत्रम् आद्गुणः इत्यस्य च इको एनच् इत्यस्य च अपवादभूतं भवति। दैत्य अरिः इत्यत्र गुणं बाधित्वा सवर्णदीर्घे कृते दैत्यारिः इति रूपं। श्रीशः विष्णुदयः इत्यादौ यनं बाधित्वा सवर्णदीर्घे कृते तानि लक्ष्यानि इष्टानि सिद्ध्यन्ति। अत्र इको एनच् इत्यस्मात् सूत्रात् अचि इति पदम् अनुवृत्तम्। तस्य किं प्रयोजनम्? तर्हि उच्यते अकः सवर्णे अचि परे एव दीर्घः एकादेशो भवति इति। तर्हि वर्णेषु द्वैविध्यम्, एकः अच् एकः हल्। अचि इत्यस्य अननुवृत्तौ सवर्णे हलि परे च दीर्घ एकादेशः स्यात् इत्यर्थः स्यात्। यदा अकः परत्र सवर्णः हल् भवति तदानीमपि पूर्वपरयोः स्थाने दीर्घः एकादेशः स्यात् इत्यर्थः स्यात्। तर्हि तादृशं लक्ष्यमस्ति वा इति चेत् तदुच्यते। कुमारी शेते इति स्थितिः। अत्र कुमारी इत्यत्र ईकारः अक्, ततः परत्र शकारः हल् प्रत्याहारान्तर्भूतः वर्तते। ईकार शकारयोः सवर्णसंज्ञा वर्तते। ईकारः तालव्यः विवृताभ्यन्तरप्रयत्नवान् च। एवमेव शकारोऽपि तालव्यः तथा
विवृतमूष्मणां स्वराणां च इत्युक्तं शकारः ऊष्मवर्णः भवति, अतः शकारस्यापि आभ्यन्तर प्रयत्नः विवृतः। अतः ईकार शकारयोः स्थान आभ्यन्तर प्रयत्न साम्यात् अस्ति सवर्ण संज्ञा। यदि अचिपदं नानुवर्तेत अकः परत्र सवर्णः हल् वर्णश्च यदा भवति तदानीमपि दीर्घ प्रसक्तिः स्यात्। तर्हि अत्रापि ईकार शकारयोः स्थाने दीर्घः ईकारः आदेशत्वेन स्यात्। तथा सति अनिष्टं स्यात्। अचि इत्यस्य अनुवृत्तौ तु शकारः अच् प्रत्याहारान्तर्भूतो नास्ति, हल् प्रत्याहारान्तर्भूतः। तथा च सवर्णदीर्घस्य प्रसक्तिः अकः परत्र यदा सवर्णः अच् भवति तदानीमेव। यद्यपि शकारः ईकार सवर्णः तथापि सः हल् एव न तु अच् इति कारणात् तत्र दीर्घः वार्यते इति अचिशब्दानुवृत्तेः प्रयोजनं वर्तते। अतः इको एनिचि इत्यस्मात् सूत्रात् अचि इति पदम् अनुवर्तनीयमेव। इत ऊर्ध्वम् अचिपदानुवृत्तिं विनापि कुमारी शेते इत्यत्र सवर्णदीर्घवारणं संभवति इति पूर्वपक्षी आक्षिपति। तत्कथम् इति वयं पश्यामः। नाज्झलौ इति सूत्रं वर्तते। अज्झलां वर्णानां सवर्णसंज्ञा प्रतिषिध्यते तेन सूत्रेण। तर्हि ईकारः अच्, शकारः हल्, अतः तयोः वर्णयोः ईकार शकारयोः स्थानप्रयत्नैक्येपि नाज्झलौ इति सूत्रेण तयोः सवर्णसंज्ञायाः प्रतिषेधात् कुमारी शेते इत्यत्र सवर्णः वर्णः परत्र नास्ति इति कारणात् दीर्घस्य प्रसक्तिरेव न। एवं च यस्मिन् हलि परे सवर्णदीर्घस्य प्रसक्तिर्वर्तते तेन हल् वर्णेन सह ईकारस्य सवर्णसंज्ञायाः नाज्झलौ इति सूत्रेण निषेधात् यत्र अनिष्टापत्तिः प्रदर्शिता सा परिह्रियते। एवं च नाज्झलौ इति सूत्रस्य सत्वात् अत्र कुमारी शेते इत्यत्र सवर्णदीर्घस्य प्राप्तिरेव न इति अत्र पूर्वपक्षिणा आक्षिप्तम्। तत्र सिद्धान्तिना समाधानमुच्यते। नाज्झलौ इति सूत्रेण यः सवर्णनिषेधः क्रियते स च सवर्णनिषेधः ह्रस्वानाम् अज्वर्णानां तथा हल्वर्णानामेव। माहेश्वर सूत्रे आ इ वु ऋ लृ इति एते ह्रस्ववर्णाः उपदिष्टाः। अतः अच् प्रत्याहारे च ते ह्रस्ववर्णाः एव गृहीता भवन्ति। अतः अचां हलां च सवर्णसंज्ञा निषिध्यते इत्युक्ते तत्र अक्षरसमाम्नाये उपदिष्टानां वर्णानाम् अज्वर्णानाम् एव हल्वर्णानामेव सवर्णसंज्ञाया निषेधो भवति। एवं च तस्मिन् अच् प्रत्याहारे दीर्घवर्णस्य असत्वात् दीर्घ ईकारेण सह शकारस्य सवर्णसंज्ञा निषेधः न भवति। एवं च दीर्घ ईकारेण सह शकारस्य नाज्झलौ इति सूत्रेण सवर्णसंज्ञा निषेधः न भवति। प्रत्युत ईकार शकारयोः दीर्घ ईकारस्य शकारस्य च सवर्णसंज्ञा अस्त्येव। अतः अचिपदाननुवृत्तौ अत्र सवर्णः वर्णः परत्र वर्तते इति कारणात् कुमारी शेते इत्यत्र च दीर्घ स्यात् इति सिद्धान्तिना समाहितम्। एवम् उक्ते च पुनः तत्र पूर्वपक्षिणा प्रश्नः कृतः। नाज्झलौ इत्यस्मिन् सूत्रे अत्र अच् प्रत्याहारे दीर्घ ईकारस्य ग्रहणं न स्यात् नाम केवलम् अ इ वु ऋ लृ एते ह्रस्ववर्णाः उपदिष्टाः स्यान् नाम माहेश्वर सूत्रे। तथापि नाज्झलौ इति सूत्रेण दीर्घ ईकारस्य शकारस्य च सवर्णसंज्ञा निषिद्धा भवति। कथमिति चेत् तदुत्तरं सूत्रं वर्तते अणुदित्सवर्णस्य चा प्रत्ययः इति। अतः अण् उदिच्च सवर्णस्य ग्राहको भवति इति तेन बोधनात् नाज्झलौ इत्यस्मिन् सूत्रे अच् प्रत्याहारेण बोध्यमानेन इकारेण स्वसवर्णभूतस्य ईकारस्यापि ग्रहणं भवति।
इकार ईकारयो सवर्ण संज्ञाया सत्वात् इकार ईकारयोः इकारस्य ईकारस्य च तालुस्थानं विवृताभ्यंतर प्रयत्नवत्वाच्च तयोः परस्परं सवर्ण संज्ञा वर्तते। अतः नाज्जलौ सूत्रे वर्तमाने अच् पदेन बोध्यमानः यः इकारः तेन इकारेण अनुदित सूत्र बलात् दीर्घ इकारस्यापि ग्रहण प्रसंगे दीर्घ इकारस्य च हल् वर्णेन सह सवर्ण संज्ञा निषिद्धा भवति। अतः दीर्घ इकारस्य शकारस्य च पुनः नाज्जलौ इति सूत्रेण सवर्ण संज्ञा निषिद्धा भवति इति कारणात् पुनः कुमारी शेते इत्यत्र सवर्ण दीर्घस्य प्रसक्तिर्न इति पुनः पूर्वपक्षिणा आक्षिप्तम्। तदानीं सिद्धान्ती समादधति। सिद्धान्तिना समाधानम् उक्तं नाज्जलौ इत्यस्मिन् सूत्रे अनुदित सूत्रबलेन इकारेण दीर्घ इकारस्य ग्रहणं न स्यात्। यतोहि आदौ वर्णानाम् उपदेशः माहेश्वर सूत्रेण भवति, ततः परं प्रत्याहारः इत्संज्ञा भवति, इत्संज्ञोत्तरं प्रत्याहारा सिद्ध्यन्ति, प्रत्याहार सिद्ध्यनन्तरं सवर्ण संज्ञा, ततः परं सवर्ण संज्ञाया निषेधः नाज्जलौ सूत्रेण, ततः परं सवर्ण ग्राहकत्वं बोध्यते अनुदित सूत्रेण। एवं च नाज्जलौ इति सूत्र रचनोत्तरमेव अनुदित इति सूत्रं रचितम्। अतः नाज्जलौ इति सूत्रं वयं यदा पठामः तदानीम् अनुदित सूत्रार्थ ज्ञानाभावात् नाज्जलौ सूत्रस्थ अच् पदेन स्वसवर्णानां ग्राहक ज्ञानाभावात् तत्र अच् बोध्येन इवर्णेन स्वसवर्णस्य ग्रहणस्य संभवो नास्ति। अतः नाज्जलौ सूत्रान्तर्भूत अच् शब्दवाच्य इकारेण दीर्घ इकारस्य ग्रहणस्य प्रसक्तिरेव न वाक्यापरिसमाप्तेः इति न्यायात्। अर्थात वर्णोपदेशमारभ्य अनुदित सूत्र पर्यन्तम् अनुदित सूत्रेण सवर्ण ग्राहक बोधन पर्यन्तम् इदमेकं वाक्यम्। तर्हि तस्मिन् वाक्यान्तर्गते एकस्मिन् पदे तद्वाक्यार्थस्य समन्वयः न संभवति इति कारणात् नाज्जलौ सूत्रे वर्तमानेन अच् पदबोध्येन इवर्णेन दीर्घ इकारस्य ग्रहणं नैव भवति। अतः दीर्घ इकारस्य शकारस्य च सवर्ण संज्ञा न निषिद्धा। अर्थात ईकारस्य शकारस्य च सवर्ण संज्ञा सुतरां वर्तते एव। एवं सति तद्वारणाय अचि इति पदम् अनुवर्तनीयमेव। कुमारी शेते इत्यत्र सवर्ण दीर्घवारणाय ईकाराद् अकः परत्र हल् अस्ति, सवर्णः हल् अस्ति, न तु सवर्णः अच् इति कारणात् तत्र दीर्घ ईकार देशः एकादेशः वार्यते इति सिद्धान्तिना समाधानम् उक्तम्। ततः परं नाज्जलौ इति सूत्रं प्रत्याख्यातं वर्तते भाष्यकारेण। तत्र अकारहकारयोः इकारशकारयोः ऋकारशकारयोः लकारसकारयोश्च सवर्णसंज्ञा प्राप्ता एतेषां वर्णानाम् अकारहकारयोः स्थानप्रयत्नसाम्यात् इकारशकारयोः स्थानप्रयत्नसाम्यात् ऋकारशकारयोः स्थानप्रयत्नसाम्यात् लकारसकारयोश्च स्थानप्रयत्नसाम्यात्। अतः नाज्जलौ इति सूत्रम् आरब्धम्। तत्प्रयुक्त दोषास्तु पूर्वस्मिन् पाठे नाज्जलौ इत्यस्मिन् पाठे एव प्रयुक्तः वर्तते। अन्यथा दधिहरति इत्यादौ यनादेशः स्यात् सवर्णदीर्घः स्यात् इत्यापत्तिः दत्ता। अतः नाज्जलौ इति सूत्रेण तेषां वर्णानां परस्परं सवर्णसंज्ञा वारिता, परन्तु नाज्जलौ इति सूत्रं प्रत्याख्यायते। तर्हि कथम् एतेषां वर्णानां परस्परं सवर्णसंज्ञा वार्यते इति प्रश्ने तत्र प्रयत्नभेदः कल्पितः। अज्वर्णानाम् ऊष्मवर्णानां विवृतमूष्मणां स्वराणां च इत्युक्तत्वात् ऊष्मवर्णानाम् अज्वर्णानां च विवृतः अभ्यन्तर प्रयत्नः। परन्तु इदानीं द्वयोः वर्णयोः अज्वर्णयोः अज्वर्णस्य ऊष्मवर्णस्य च प्रयत्नभेदः परिकल्प्यते। अज्वर्णाः विवृताभ्यन्तर प्रयत्नवन्तः भवन्ति, ऊष्मवर्णाः ईषद्विवृताभ्यन्तर प्रयत्नवन्तः भवन्ति। तर्हि अज्वर्णस्य एतैः ह श ष स इत्येतैः हल् वर्णैः सह प्रयत्नभेदात् अज्वर्णानां विवृतः आभ्यन्तर प्रयत्नः, ऊष्मवर्णानाम् ईषद्विवृतः आभ्यन्तर प्रयत्नः, तथा च अकारहकारयोः स्थानसाम्येपि कंठस्थानसाम्येपि
आभ्यंतर प्रयत्न भेदः वर्तते इति कारणात् अकार हकार्यो सवर्ण संज्ञा न। एवमेव इकार शकारयोः तालुस्थान साम्येपि प्रयत्न भेदात् तयोः सवर्ण संज्ञा न। एवं रीत्या प्रयत्न भेदं परिकल्प्य नाज्झलौ इति सूत्रं प्रत्याख्यातम्। एवं च नाज्झलौ इतीदं सूत्रं प्रत्याख्यातं चेदपि तत्र पूर्वोक्त प्रयत्न भेदद्वारैव कुमारीशेते इत्यत्र सवर्ण दीर्घः वार्यते। एवं सति अचीति पदानुवृत्तेः आवश्यकता नास्ति। तर्हि अकः परत्र यदा आयिवुरुलु एते वर्णा भवन्ति तदानीमेव सवर्ण दीर्घस्य प्रसक्तिः। अतः अकोकि दीर्घः इत्येव सूत्रं कर्तुं शक्यम् इति तत्र ग्रन्थकारेण उक्तं वर्तते। एवं च अकस्सवर्णे दीर्घः इत्यत्र अचिपदानुवृत्तेः आवश्यकता नास्ति, किञ्च अकोकि दीर्घः इत्येव सूत्रं कर्तुं शक्यते इत्यायाति। इतः परम् एङः पदान्तादति इति इदं सूत्रम् अधिकृत्य अग्रे प्रतिपादयामि। एङः पदान्तादति इति सूत्रम्। एङः पदान्तात् अति इति त्रिपदात्मकमिदं सूत्रम्। एकः पूर्वपरयो इत्यस्मिन् अधिकारे वर्तते। पदान्तादेङः यदा ह्रस्वकारः परत्र भवति तदानीं पूर्वरूपम् एकादेशः विधीयते। अमि पूर्वः इत्यस्मात् पूर्वः इति पदम् अनुवर्तते। एङि पररूपम् इत्यस्मात् रूपम् इत्यनुवर्तते। पदान्तादेङः अतिपरे पूर्वरूपम् एकादेशस्यादित्यर्थः सिद्धः। हरे अव, हे हरे अव, हरिशब्दस्य संबोधने एकवचने हरे इति रूपम्। अव इति अवरक्षणे धातोः लोटि मध्यमपुरुषे एकवचने रूपम्। हरे अव, अत्र हरे इति सुबन्तं पदम्। पदान्ते एङ् वर्तते, ततः परत्र ह्रस्वः अव इत्यत्र अकारः वर्तते। अतः पूर्वपरयोः स्थाने एकारस्य अकारस्य च स्थाने पूर्वरूपम् आदेशत्वेन प्रवर्तते। तर्हि हरेव इति रूपं सिद्ध्यति। अत्र एचोयवायावः इति सूत्रेण अयादेशे प्राप्ते अयादेशं बाधित्वा एङः पदान्तादति इत्यनेन पूर्वरूपम्। एतावता एङः पदान्तादति इति सूत्रेण एचोयवायावः इत्यस्य बाधे एचोयवायावः इत्यस्य वैयर्थ्यं न। अपदान्तस्थले यत्र एकारः भवति अथवा ओकारः भवति तत्र अय्यादेशः अवादेशश्च प्रवर्तते। यथा हरे ए चतुर्थेकवचने हरिशब्दात् ङे प्रत्यये कृते हरि ए इति जाते, तत्र गिसंज्ञायासत्वात् घेर्ङिति इति सूत्रेण गुणे हरे ए इति जाते। हरे इत्यत्र यो एकारः सः पदान्ते नास्ति, तत्र अयादेशः प्रवर्तते, हरये इति रूपं सिद्धम्। एवं च अपदान्तस्थले एचोयवायावः इत्यस्य प्रवृत्तिर्भवति च यत्र पदान्ते एङ् ततः परत्र ह्रस्वकारश्च वर्तते तत्र एङः पदान्तादति इत्यनेन पूर्वरूपम्। एवं च एकारात् परत्र अन्ये अज्वर्णाः यदा भवन्ति ह्रस्वकारं विहाय तत्र एचोयवायावः इत्यस्य प्रवृत्तिः। ततः परं विष्णो अव इत्यत्र पूर्वरूपे कृते विष्णोव अनेन सूत्रेण पदान्ते वर्तते एङ्, एङ् प्रत्याहारे द्वौ वर्णौ वर्तेते एकारः ओकारश्च। एवं च पदान्ते वर्तमानात् ओकारात् ह्रस्वकारः परत्र वर्तते, तत्र पूर्वरूपे कृते विष्णोव। तत्र अवादेशे प्राप्ते अवादेशं बाधित्वा अनेन सूत्रेण पूर्वरूपं प्रवर्तते। एवं च अवादेशश्च अपदान्तस्थले अथवा ह्रस्व अकार भिन्न अज्वर्णे परे च चारितार्थ्यम् अस्ति अवादेशस्य। एवं अयादेश विषयेपि ज्ञातव्यम्। ततः परम् अत्र सूत्रे पदान्तादिति पदं किमर्थम् इति प्रश्नः। प्रश्नस्य अयमाशयः ङसिङसोश्च इति उत्तरत्र सूत्रं वर्तते। तत्सूत्रारम्भ सामर्थ्यादेव इदं सूत्रं पदान्ते प्रवर्तते इति ज्ञातुं शक्यते। एवं सति अत्र सूत्रे पदान्तादिति पदं किमर्थम् इति प्रश्नः। तत् कथम् उत्तरसूत्रेण ङसिङसोश्च इति सूत्रेण किं प्रतिपाद्यते येन अस्य सूत्रस्य पदान्ते प्रवृत्तिरिति ज्ञातुम् उच्यते। ङसिङसोश्च इति सूत्रस्य अर्थं पश्यामः। एङः पदान्तादति इत्यस्मात् सूत्रात् अति इति पदं तत्र अनुवर्तते, एङः इति च अनुवर्तते। एङः ङसिङसो अतिपरे पूर्वरूपम् एकादेशस्यादिति सूत्रस्य अर्थः।
तर्हि ङसिङसोः यो अकारः तस्मिन् परे एङः परत्र यदा ङसिङसो अकारः भवति तदानीं पूर्वरूपं वक्तव्यमिति। तर्हि अत्र पदान्तादिति पदाभावे एङः अति इति सूत्रसत्वे तेनैव सूत्रेण एङः अति इति सूत्रेणैव ङसिङसोः ह्रस्वकारे परे एङः परत्र तत्रापि पूर्वरूपसिद्ध्या हरेः गोः इत्यादि रूपे सिद्धे ङसिङसोश्च इति सूत्रं व्यर्थम् इत्यायाति। तर्हि ङसिङसोश्च इति सूत्रं व्यर्थं सत् किं ज्ञापयति? एङः पदान्तादति इत्यस्य पदान्ते प्रवृत्तिं ज्ञापयति। उदाहरणेन इतोपि स्पष्टं करिष्यामि। हरिशब्दात् ङस् प्रत्यये परे अथवा ङसि प्रत्यये परे हरि ङस् इति जाते अनुबन्धलोपे हरि अस् इति स्थितिः। ङित्वात् हरिशब्दस्य च गिसंज्ञायाश्च सत्वात् ङसिङसोः ङित्वाच्च तं ङितं प्रत्ययं निमित्तीकृत्य घेर्ङिति इति सूत्रेण गुणे हरे अस् इति रूपम्। तत्र हरे अस् इत्यवस्थायां ङसिङसोश्च इत्यनेन एकारस्य ङसिङसोः अकारस्य च स्थाने मिलित्वा पूर्वरूपे कृते हरेस् इति रूपम्। तत्र ऋत्वे विसर्गे हरेः इति रूपम्। एवं शम्भोः इत्यत्रापि शम्भुशब्दात् ङसिङसोः परयोः तत्र अनुबन्धलोपोत्तरं घेर्ङिति सूत्रेण गुणे शम्भो अस् इति जाते ङसिङसोश्च इति सूत्रेण पूर्वरूपे शम्भोस् ततः परं ऋत्वे विसर्गे शम्भोः इति रूपम्। एवं च एङः अति इति सूत्ररचनेनैव शम्भोः हरेः इत्यादीनां रूपे सिद्धे पुनः ङसिङसोश्च इति सूत्रं व्यर्थं सत् किं ज्ञापयति? एङः पदान्तादति इति सूत्रस्य पदान्तविषयत्वं ज्ञापयति। एवं ङसिङसोश्च इत्यारम्भसामर्थ्यादेव तद्गतपूर्वसूत्रस्य पूर्वरूपविधायकस्य अस्यापि एङः पदान्तादति इत्यस्यापि पदान्ते प्रवृत्तौ ज्ञापितायां सत्यां पुनः पदान्तादिति पदं किमर्थम् इति चेत् उत्तरार्थम्। एवं सति एङः पदान्तादति इत्यस्मिन् सूत्रे पदान्तादिति पदम् उत्तरत्रानुवृत्त्यर्थम्। कुत्र? इकोसवर्णे शाकल्यस्य ह्रस्वश्च इत्यस्मिन् सूत्रे अनुवृत्त्यर्थम्। पदान्ताः ये वर्णाः तेभ्यः यदा असवर्णः अच् परत्र भवति तत्र ह्रस्वः विकल्पः प्रकृतिभावश्च विकल्पेन विधीयते। एवं च तत्र अपदान्ते प्रकृतिभावस्य ह्रस्वादेशस्य च वारणाय तत्र पदान्तादित्यस्य अनुवृत्तेः आवश्यकत्वं वर्तते। अतः तत्र अनुवृत्त्यर्थम् अत्रैव स्पष्टार्थञ्च पदान्तादिति पदम् अत्रैव उपात्तम्। अत्र स्पष्टार्थम् उपात्तं पदान्तादिति पदम् उत्तरत्र अनुवर्तते इति ज्ञातव्यम्। इतः परं सर्वत्र विभाषा गोः इदं सूत्रम् अधिकृत्य किञ्चित् अत्र प्रतिपादयामि। अस्मिन् सूत्रे ज्ञातव्याः अंशाश्च आदौ सूत्रार्थः, सर्वत्र शब्दार्थः, उदाहरणञ्च। ततः परं दलसार्थक्यम्, एङन्त पदान्तदलयोः सार्थक्यं कथ्यते। ततः परम् अत्र क्वचित् अनिष्ट वारणाय लक्षणप्रतिपदोक्तपरिभाषा आश्रिता च तस्याः परिभाषायाः अर्थम् उक्त्वा ततः परं तस्याः अनित्यत्वे प्रमाणं च उच्यते। तेन तस्याः परिभाषायाः वर्णग्रहणे अप्रवृत्तिरुच्यते। तस्य अनित्यत्वम् उक्त्वा अत्र क्वचित् प्रवर्तते इति ज्ञापनेन तदनिष्टापत्तिश्च वार्यते इति एते विषयाः अत्र ज्ञातव्याः वर्तन्ते। तान् विषयान् अधिकृत्य अत्र विशेषेण विश्लेषेण पश्यामः। सर्वत्र विभाषा गोः इति हि सूत्रं। सर्वत्र विभाषा गोः इति त्रीणि पदानि सन्ति। प्रकृत्यान्तः पादम् इत्यस्मात् सूत्रात् प्रकृत्या इत्यनुवर्तते। एङः पदान्तादति इत्यस्मात् सूत्रात् एङः इति पञ्चम्यन्तं पदम् अनुवर्तते। तच्च षष्ट्यन्ततया विपरिणम्यते। गोः इत्यस्य च विशेषणं भवति। गोः इत्यपि पदं षष्ट्यन्तं। तस्य विशेषणत्वात् तदन्तविधिः भवति एण विधिस्तदन्तस्य इति सूत्रेण। तथा च एङन्तस्य गोः इत्यर्थः लब्धः। एङः पदान्तादति इत्यस्मात् सूत्रात् अति इति पदं च अनुवर्तते।
एवं च एङन्तस्य गोः अतिपरे ह्रस्वकारे परे प्रकृतिभावो भवति। एङन्तः गोशब्दः प्रकृत्या तिष्ठति कदा ह्रस्वे अवर्णे परे इत्यर्थः सिद्धः। सर्वत्र इत्युक्तम्। सर्वत्र नाम कुत्र? लोके वेदे च इत्यर्थः। किमर्थं तथा उक्तम्? इदानीम् इको एनचि इत्यस्मिन् सूत्रे सर्वत्र इको एनचि इत्युक्तं वा? नास्ति। तथापि तस्य उभयत्र प्रवृत्तिर्वर्तते, लोके वेदे च इति। तर्हि अत्र मात्रं किमर्थं सर्वत्र इति चेत् अत्र छन्दसि इति वा नानुवर्तते। तर्हि वेदे अस्य प्रयोगवारणाय किम सर्वत्र इति वक्तव्यस्य आवश्यकता अपि नास्ति। किमर्थं सर्वत्र इत्युक्तम् इति चेत् यजुष्युरः इति पूर्वत्र सूत्रं वर्तते। ततः यजुषी इति पदस्य सम्बन्धः स्यात् इति भिया तद्वारणाय सर्वत्र इत्युक्तम्। येन अत्र यजुषी इति शब्दस्य सम्बन्धो नास्ति। अतः लोके वेदे च, सर्वत्र नाम लोके लौकिकप्रयोगे वैदिकप्रयोगे च इत्यर्थः सिद्धः। च लोके वेदे च एङन्तस्य गोशब्दस्य प्रकृतिभावो भवति कदा ह्रस्वे अवर्णे परे। तदेव उक्तं लोके वेदे च एङन्तस्य गोः अतिपरे वा प्रकृतिभावः स्यात्। पदान्तादित्यनुवृत्तं सप्तम्यन्ततया परिणमते पदान्ते। तत्पञ्चम्यन्तं पदं सप्तम्यन्ततया परिणमते। पदान्ते यदा एङन्तगोशब्दः भवति, एङ् यदा पदान्ते भवति गोशब्दश्च भवति तदानीं ह्रस्ववर्णे परे प्रकृतिभावो भवति सूत्रस्य अर्थः। एतदनन्तरम् अस्य उदाहरणं पश्यामः। गो अग्रम, गोः अग्रम इति समासः क्रियते। तत्र अन्तर्वर्ति सुपा तत्र गोशब्दस्य पदत्वं वर्तते। च पदान्ते एङ् वर्तते। च एङन्तः गोशब्दः स च एङ् पदान्ते वर्तते। ततः परत्र ह्रस्वकारः वर्तते इति कारणात् अत्र प्रकृतिभावो भवति, विकल्पेन भवति, विभाषा इत्युक्तत्वात्। एवं च प्रकृतिभाव अभावपक्षे एङः पदान्तादति इति सूत्रेण पूर्वरूपे गोग्रम इति रूपं सम्पन्नं भवति। एवं च अत्र रूपद्वयं सिद्ध्यति, गो अग्रम गोग्रम इति रूपम्। एतदभावपक्षे अग्रे अवङ्स्फोटायनस्य इति सूत्रेण अवङ्आदेशे कृते गव अग्रम ततः परं सवर्णदीर्घे गवाग्रम इति रूपम् आहत्य अत्र त्रीणि रूपाणि भवन्ति। एवं च सूत्रार्थः तदुदाहरणं च ज्ञातम्। ततः परं दलसार्थक्यं पश्यामः। एङन्तस्य इति किमर्थम् उक्तं? लोके वेदे च गोः अतिपरे वा प्रकृतिभावः स्यात् पदान्ते इत्येव उच्यताम्। चित्रग्वग्रम इत्यत्र प्रकृतिभावः स्यात् अत्र एङन्तस्य इति पदाभावे। चित्रगुः, चित्राः गावः यस्य सः स चित्रगुः, बहुव्रीहि समासः कृतः। चित्रगोः अग्रम, चित्रगु अग्रम इति भवति। अत्र गोशब्दस्य गोस्त्र्योरुपसर्जनस्य इति सूत्रेण ह्रस्वः आगतः, तर्हि चित्रगु इति जातम्। एवं च एकदेशविकृतन्यायेन अयं गोशब्द एव, तत्र ओकारः ह्रस्वतां गतः, तावता अयं गोशब्द भिन्नः इति वक्तुं न शक्यते। छिन्नेपि पुच्छे श्वाश्वैव, तर्हि चित्रगुशब्दे वर्तमानः गुशब्दोऽपि गोशब्द एव एकदेशविकृतन्यायेन। अतः एङन्तस्य इति पदाभावे अत्र गोशब्दः वर्तते, ततः परत्र ह्रस्वकारः वर्तते इति कारणात् अत्रापि प्रकृतिभावः स्यात्, चित्रगु अग्रम इत्यनिष्टं स्यात्। इष्यते तु अत्र यनादेशः चित्रग्वग्रम इति रूपम् इष्टम्। एङन्तस्य इत्युक्तम्। यद्यपि अत्र चित्रगु इत्यत्र एकदेशविकृतन्यायेन गोशब्दत्वं वर्तते तत्र गुशब्दे इति वक्तुं शक्यते, तथापि तस्य एङन्तत्वं नास्ति। तत्र विद्यमानस्य ओकारस्य गोस्त्र्योरुपसर्जनस्य सूत्रेण ह्रस्वः आगतः इति कारणात् तस्य एङन्तत्वं व्यपगतम्। अतः अत्र प्रकृतिभावो न, अतः यनादेशः भवति चित्रग्वग्रम इति इष्टं रूपं सिद्ध्यति। ततः परं पदान्ते इति किमर्थम् उक्तम्? पदान्ते इति पदाभावे गोः इति इदं रूपं न स्यात्, तत्रापि प्रकृतिभावः स्यात्। गोशब्दात् षष्ठ्याम् अथवा पञ्चम्यां ङस् प्रत्यये वा ङसि प्रत्यये वा कृते तत्र अनुबन्धलोपोत्तरं गो अस् इति जाते। इदानीम् एङन्तः वर्तते अयं गोशब्दः, ततः परत्र ह्रस्वकारश्च वर्तते इति अत्रापि प्रकृतिभावः स्यात्। इष्यते तु अत्र ङसिङसोश्च इत्यनेन पूर्वरूपं, पूर्वरूपे कृते गोस् इति रूपं, रुत्वे विसर्गे गोः इति रूपं सिद्ध्यति। यदि अत्र पदान्ते इति नोच्यते तर्हि अत्रापि प्रकृतिभावः स्यात्।
अत्र ओकारः पदान्ते नास्ति, अतः अत्र प्रकृतिभावो न अपितु पूर्वरूपं भवति, गोः इति रूपं सिद्ध्यति। एतदनन्तरं चित्रगु शब्दस्य संबोधन एकवचने चित्रगो हे चित्रगो इति रूपं। तर्हि हे चित्रगो अग्रम इति अस्मिन् लक्ष्ये अत्र सर्वत्र विभाषा गो इति सूत्रेण प्रकृतिभावः प्राप्तः। तत्रस्तु पूर्वरूपम् इष्यते, चित्रगोग्रम इति पूर्वरूपम् इष्यते, परन्तु प्रकृतिभावः प्राप्तः। हे चित्रगो अग्रम, यथा वा हरे अव विष्णो अव इत्यादौ पूर्वरूपेण हरे व विष्णो व इति रूपं सिद्ध्यति, तद्वत् हे चित्रगो अग्रम इत्यत्र च पूर्वरूपम् इष्यते नित्यतया। परन्तु तत्र पदान्ते वर्तते एङ्, गो शब्दश्च वर्तते। तत्र हे चित्रगु सु इत्यवस्थायां तस्य संबुद्धि संज्ञा वर्तते, एकवचनं संबुद्धिः इत्यनेन। ततः परं ह्रस्वस्य गुणः इति सूत्रेण गुणे कृते हे चित्रगो सु इति जाते, एङ् ह्रस्वात् संबुद्धै सूत्रेण संबुद्धिलोपे कृते हे चित्रगो इति रूपं। तर्हि तत्र गो शब्दः वर्तते, तस्य एङन्तत्वं वर्तते, पदान्ते च वर्तते तत्र एङ्। अतः एङन्तस्य गो शब्दस्य ह्रस्वकारः च परत्र वर्तते इति कारणात् तस्य प्रकृतिभावः स्यात्, पूर्वरूपं न स्यात् इत्यापत्तिः दत्ता। तर्हि तत्र प्रकृतिभावः कथं वार्यते इति चेत् लक्षणप्रतिपदोक्तपरिभाषाम् आश्रित्य। लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति हि परिभाषा। सा परिभाषा किं कथयति? लाक्षणिकस्य प्रतिपदोक्तस्य च ग्रहणे संभवे प्रतिपदोक्तस्यैव ग्रहणं कर्तव्यम् इति। लाक्षणिकं नाम लक्षणेन संपन्नं लाक्षणिकम्, अर्थात् शास्त्राणां संचारेण यद्रूपं निष्पद्यते तद् लाक्षणिकम् इति, तद्भिन्नं प्रतिपदोक्तम् इति ज्ञातव्यम्। एवं च अत्र प्रतिपदोक्त एङन्तगो शब्दः ग्राह्यः इत्युच्यते। तर्हि चित्रगो इत्यत्र गो शब्दस्तु वर्तते, एङन्तश्च वर्तते, परन्तु न सः प्रतिपदोक्त एङन्तगो शब्दः, अपितु चित्रगु इत्यवस्थायां तत्र ह्रस्वस्य गुणः इति लक्षणस्य संचारेण तत्र ओकारः आगतः, एवं च तस्य गो शब्दस्य एङन्तत्वं लब्धम्। एवं च तत्र एङन्तत्वं लाक्षणिकं, न तु स्वतः सिद्धं नास्ति, स्वाभाविकं नास्ति, प्रतिपदोक्तं नास्ति। अतः प्रतिपदोक्त एङन्तः गो शब्द एव ग्राह्य इति कारणात् तत्र लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति परिभाषामादाय तस्य एङन्तगो शब्दत्वेन ग्रहणं नास्ति, प्रतिपदोक्त एङन्तगो शब्दत्वेन ग्रहणं नास्ति। तर्हि सर्वत्र विभाषा गो इत्यस्य अर्थः किं भवति? लोके वेदे च प्रतिपदोक्त एङन्तस्य गो शब्दस्य ह्रस्वकारे परे प्रकृतिभावः स्यात् पदान्ते इत्यर्थः वक्तव्यः। तर्हि तादृशस्य सन्निवेशस्य तत्र असत्वात्, प्रतिपदोक्त एङन्तस्य गो शब्दस्य तत्र असत्वात् ह्रस्वकारः परत्र वर्तते, एङन्तश्च सः शब्दः गो शब्दश्च भवति, परन्तु प्रतिपदोक्त एङन्त गो शब्दः नास्ति इति कारणात् तत्र प्रकृतिभावः नास्ति इति तत्र दोषः वारितः। अत्र पूर्वपक्षिणा आक्षिप्तं लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तपरिभाषया हे चित्रगो अग्रम इत्यत्र प्रकृतिभावस्य वारणं न संभवति इति। यतः सा परिभाषा वर्णग्रहणे न प्रवर्तते इत्युक्तं। तत्र प्रमाणं च उक्तं, तत्किमिति उक्त्वा वर्णग्रहणेऽप्यस्य प्रवृत्तिः उच्यते। तत् कथमिति पश्यामः। आदेच उपदेशेषिति इति सूत्रस्थम् उपदेशग्रहणमेव अस्याः परिभाषायाः वर्णग्रहणे अप्रवृत्तौ प्रमाणम्, अर्थात् अनित्या इत्युच्यते सा परिभाषा। तर्हि वर्णग्रहणस्थले सा परिभाषा न प्रवर्तते इति तात्पर्यम्। अतः आदेचोपदेशेषिति इति सूत्रस्थ उपदेशग्रहणेन अस्याः अनित्यत्वं ज्ञापितम्। एवं च अस्याः परिभाषायाः अप्रवृत्तिस्थलं वर्णग्रहणस्थलम् इत्यायाति। अतः वर्णग्रहणे अस्याः परिभाषायाः अप्रवृत्त्या अत्रापि वर्णग्रहणात् इदमत्र न प्रवर्तेत, चित्रगो अग्रम इत्यत्र प्रकृतिभावस्य वारणं न संभवति इत्युक्तम्। तत् कथमिति पश्यामः। आदेचोपदेशेषिति इत्यस्मिन् सूत्रे उपदेशे इति पदं मास्तु इत्याक्षेपः कृतः। तत्र उपदेशे इति पदाभावे गोभ्यां नौभ्याम् इत्यत्र
आत्वम् आक्षिप्तम् आदेशोपदेशेषु इत्यस्य अर्थः कः उपदेशे एजन्तस्य आत्वं स्यात् षिद्भिन्ने प्रत्यये परे इत्यर्थः तर्हि उपदेशे इति पदाभावे एजन्तस्य आत्वं स्यात् षिद्भिन्ने प्रत्यये परे इत्यर्थः स्यात् तर्हि गो भ्याम इत्यत्र गो इति एजन्तः भ्याम प्रत्यय परत्र वर्तते स च षित् न अतः तत्रापि आत्वं स्यात् नौभ्याम इत्यत्रापि आत्वं स्यात् इत्यापत्तिः दत्ता तर्हि तत्र आत्मवारणाय गोभ्याम नौभ्याम इत्यत्र आत्मवारणाय लिटि धातोरणभ्यासस्य इत्यस्मात् धातोः इत्यस्य अनुवृत्तिं कुर्मः प्रातिपदिकानाम् उपदेशत्वं नास्ति धातूनाम् उपदेशत्वं वर्तते तद् धातोः इत्यस्य अनुवृत्तिं कुर्मः एवं च गो शब्दो वा नौ शब्दो वा गौ इति प्रातिपदिकं वा नौ इति प्रातिपदिकं वा धातुः नास्ति तद् धातुग्रहणानुवृत्त्या तयोः वारणं सम्भवति इत्युक्तम् तयोः धातुत्वाभावात् एवं सति एजन्तस्य धातोः आत्वं स्यात् षिद्भिन्ने प्रत्यये परे इत्यर्थः स्यात् तस्य धातोः इत्यस्य अनुवृत्तौ सत्यां तर्हि अश्चैषीत् अस्तौषीत् इत्यत्र आत्वम् आपादितं चीञ्चयने धातोः लुङि प्रथमपुरुषैकवचने अचैषीत् इति रूपम् अचि सु ईति जिजाते तत्र इकारस्य सिचिवृद्धि परस्मैपदेषु इति सूत्रेण वृद्धौ अचैषीत् इति रूपं सिद्धं सकारस्य षत्वे अचैषीत् एवं अस्तौषीत् इत्यत्रापि ष्ठुञ् स्तुतौ इति धातुः स्तु अस्तु शीत् इत्यवस्थायां तत्र वृद्धौ कृतायाम् अस्तौषीत् इति रूपम् एवं च तत्र षिद्भिन्न प्रत्यय परत्र वर्तते चै स्तौ इत्यनयोः धातुत्वं च वर्तते एजन्तत्वं च वर्तते इति तत्र आत्वं स्यात् इत्यापत्तिः दत्ता तर्हि तत्र लक्षणप्रतिपदोक्त तर्हि तत्र दोषवारणाय उपदेशे इति वक्तव्यम् इत्युक्तं तर्हि उपदेशे अनयोः एजन्तत्वं नास्ति इति कारणात् अत्र इकारान्तत्वमेव उकारान्तत्वमेव वर्तते चीन् धातोः स्थुञ् धातोः इति कारणात् अत्र उपदेशे इति कथितेतु अत्र आत्वं न भवति इत्युक्तम् उपदेशे यो एजन्तः तस्यैव आत्मविधानात् अचै अस्तौ इत्यनयोः उपदेशे एजन्तत्वं नास्ति इति कारणात् आत्वं वार्यते इति समाधानम् उक्तम् तत्र लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्य ग्रहणम् इति परिभाषया एव अत्र वारणं कर्तुं शक्यमासीत् उपदेशग्रहणं विनापि यतोहि अत्र एकारो वा औकारो वा लाक्षणिकः न तु स्वभावसिद्धः अतः सिचिवृद्धिः परस्मैपदेषु इति लक्षणस्य संचारेण तत्र वृद्धिः ऐकारः आगतः वृद्धिसंज्ञक औकारः आगतः अतः प्रतिपदोक्तः नास्ति अयम् एच् इति कारणात् तयैव परिभाषया अत्र आत्मवारणे संभवे पुनः उपदेशग्रहणं व्यर्थम् तर्हि उपदेशग्रहणं व्यर्थं सत् किं ज्ञापयति अस्याः परिभाषा अनित्यत्वं ज्ञापयति तर्हि अत्र वर्णमुद्दिश्य कार्यं विधीयते च वर्णोद्देश्यक कार्यस्थले कदाचित् इयं न प्रवर्तेत इति धीः वर्तते अतएव उपदेशग्रहणेन सामान्यतः अनित्यत्वं प्रतिपाद्यते चेदपि विशेषतः कुत्र तस्य अनित्यत्वम् इति विशेषाकांक्षायां वर्णग्रहणे अस्या परिभाषाया अप्रवृत्तिरुच्यते इति परन्तु एवं यदुक्तं वर्णग्रहणे अस्या अप्रवृत्तिः इति प्रकृते तत्र गो चित्रगो अग्रमित्यत्रापि वर्णम् उपादाय कार्यं विहितम् इति कारणात् अत्रापि कदाचित् सा परिभाषा न प्रवर्तेत अतः तया परिभाषया वारणं न संभवति हे चित्रगो अग्रमित्यत्र प्रकृतिभावस्य वारणं न संभवति इति पूर्वपक्षस्य आक्षेपः परन्तु यदुक्तं वर्णग्रहणे इयं न प्रवर्तते इति तदसत् केवलं तज्ज्ञापकम् उपदेशे इति पदं केवलम् अस्य अनित्यत्वप्रतिपादकमात्रं न तु वर्णग्रहणे अप्रवृत्तिप्रतिपादकम् अतः वर्णग्रहणेपि प्रवर्तते अन्यथा ओत् इति सूत्रभाष्य विरोधः जायते ओत् इति सूत्रं किं कथयति ओदन्तः निपातः प्रगृह्यसंज्ञको भवति इति कथयति अदो अभवत् इत्यत्र अनया परिभाषया लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति परिभाषया अदो इत्यस्य ओदन्तस्य निपातस्य प्रगृह्यसंज्ञा वार्यते यदि वर्णग्रहणे सा परिभाषा न प्रवर्तेत तर्हि तां परिभाषाम् आदाय अदो भवत् इत्यत्र प्रगृह्यसंज्ञा वारिता तत्र पूर्वरूपं कृतम् अदो भवत् इति रूपं सिद्धं सः च्विप्रत्ययान्तः सः शब्दः अदः अनदः अदः अभवत् अदो भवत् तर्हि च्विप्रत्ययान्तस्य प्रगृह्यसंज्ञा वारणीया इत्यदर्थं वार्तिककारेण वार्तिकं च आरब्धम् ओतश्च्विप् प्रतिषेधः इति तद्वार्तिकं प्रत्याख्यातं लक्षणप्रतिपदोक्तयोः प्रतिपदोक्त
सैव ग्रहणमिति परिभाषाम् आदाय अदो भवति इत्यत्र नायं प्रतिपदोक्तः ओदन्तः अपितु लाक्षणिकः ओदन्तः निपातः अतः अस्य प्रगृह्यसंज्ञा न भवति इति इमां परिभाषाम् आदाय अत्र दोषं वारयित्वा तद् ओतश्च्युत् प्रतिषेध इति वार्तिकं प्रत्याख्यातम्। तर्हि इदं भाष्यं विरुध्येत यदि वर्णग्रहणे अस्य अप्रवृत्तिरुच्यते चेत् एतद् भाष्य विरोध परिहाराय तस्या परिभाषाय वर्णग्रहणेपि प्रवृत्तिर्वक्तव्या। अतः उपदेशग्रहणं केवलं तस्य अनित्यत्व प्रतिपादकमेव, वर्णग्रहणे अप्रवृत्ति प्रतिपादकं नास्ति। अतः वर्णग्रहणेपि क्वचित् प्रवर्तते एव। यदि प्रवर्तते तेनैव रूपेण अत्रापि तस्याः परिभाषायाः सञ्चारं कृत्वा हे चित्रगो अग्रम् इत्यत्र प्रकृतिभाववारणं सम्भवति। प्रकृतिभावे वारिते हे चित्रगोग्रम् इति रूपं सिद्धं भवति। अतः लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणमिति परिभाषा अत्र प्रवर्तते, हे चित्रगोग्रम् इति इष्टं रूपं च सिद्ध्यति।